ओम श्री गणेशाय नमः। अथ श्री गणपत अथर्वशीर्षां हरिः ओम। नमस्ते गणपतये त्वमेवं प्रत्यक्षं तत्त्वमसि, त्वमेवं केवलं कर्तासि, त्वमेवं केवलं धर्तासि, त्वमेवं केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षात् आत्मासि नित्यं ऋचं वच्मि सत्यं वच्मि। अवत्वं माम् अववक्तारम् अवसोतारम् अवदातारम् अवधातारम् अवानुचानवशिष्यम् औपश्चात्तात औपुरस्तात्तात अवचोत्तरात्तात अवदक्षिणात्तात अवचूर्धात्तात अवाधरात्तात सर्वतो मा पाहि पाहि समन्तात। त्वां वाङ्मनयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्मामयः। त्वां सच्चिदानन्दद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्तो जायते, सर्वं जगदिदं त्वयि तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं कालत्रयातीतः, त्वं देहत्रयातीतः, त्वं मूलाधारस्थोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं। त्वां ब्रह्मा त्वां विष्णुस्त्वां रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मा भूर्भुवः स्वरोमा। गणादिपूर्वमुच्चार्य वणनादितदन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम्। एतत्त्वमनुस्वरूपं गकारः पूर्वरूपम्, अकारो मध्यमरूपम्, अनुस्वारः श्रायन्तरूपम्, बिन्दुरुत्तररूपम्। नादः सन्ध्यानां संहिता सन्धिः, सहसा गणेशविद्या गणकऋषिः निचद्गायत्री छन्दः। श्रीमहागणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशाङ्कुशधारणम् अभयं वरदं हस्ते बिभ्राणां मूषकध्वजम्। रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं, रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं। भक्तानुकम्प्यं देवं जगत्कारणमुच्यतम्। आविर्भूतं च सृष्टयादौ प्रकृतेः पुरुषात् परम्। एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो वातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्नविनाशन्ये शिवसुताय श्रीवरदमूर्तये नमो नमः। एतद् अथर्वशीरो योधीते स ब्रह्मभूयाय कल्पते, स सर्वविघ्नैर्बाध्यते, स सर्वतः सुखमीधते। स पञ्चमहापातककोपपातकाता प्रमुच्यते। सायमधीयानो दिवस्कृतं पापं नाशयति, प्रातर्धीयानो रात्रिकृतं पापं नाशयति।
सायः प्रातो प्रमुज्यनो अपापो भवति धर्मार्थकाम मोक्षं च विन्दति। इदम् अथर्वशीर्षमशिष्यानदेयम् यो यदि मोहादास्यति स पापीयान् भवति। सहर्ता वर्तनाध्यं यं कामधीते तमनेन साधयेत। अनेन गणपतिभिखिञ्चति सह वाग्मी भवति। चतुर्थामनुपश्यति स विद्यावान् भवति। इत्यत् अथर्ववाक्यं ब्रह्माद्याचरणं विद्यात न बिभेति कदाचनेति। यो दूर्वाङ्कुरैर्जयति स वैष्णवमो भवति। यो लार्जैर्जयति सह यशोवान् भवति। सह मेधावान् भवति। यो मोदकसहस्रेण जयति स वाञ्छितफलवाप्नोति। यः साज्यसमभिर्जयति स सर्वं लभते। स सर्वं लभते। अष्टो ब्राह्मणानां समृग्य हित्वा सूर्यवर्चसि भवति। सूर्यग्रहे महानद्या प्रतिमा सन्निधौ वाजपत्तो सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते। महापापात् प्रमुच्यते। महादोषात् प्रमुच्यते। स सर्वं विविध भवति। स सर्वविद भवति य एवं वेदः। ॐ श्री गणेशाय नमः। अथ श्री गणपति अथर्वशीर्षां हरिः ॐ। नमस्ते गणपतये त्वमेवं प्रत्यक्षं तत्त्वमसि। त्वमेवं केवलं कर्तासि। त्वमेवं केवलं धर्तासि। त्वमेवं केवलं हर्तासि। त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षात् आत्मासि नित्यं। ऋचं वच्मि सत्यं वच्मि। अवत्वं माम् अवक्तारम् अवसोतारम् अवदातारम् अवधातारम् अवानुचानवशिष्यम् औपश्चात्तात औपुरस्तात्तात अवचोत्तरात्तात अवदक्षिणात्तात अवचूर्धात्तात अवाधरात्तात सर्वतो मा पाहि पाहि समन्तात। त्वां वाङ्मनयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्मामयः। त्वां सच्चिदानन्दद्वितीयोऽसि। त्वं प्रत्यक्षं ब्रह्मासि। त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्त्वो जायते। सर्वं जगदिदं त्वयि तिष्ठति। सर्वं जगदिदं त्वयि लयमेष्यति। सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः। त्वं चत्वारि वाक्पदानि। त्वं गुणत्रयातीतः। त्वं कालत्रयातीतः। त्वं देहत्रयातीतः। त्वां मूलाधारस्थोऽसि नित्यं। त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं। त्वां ब्रह्मा त्वां विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मा भूर्भुवः स्वरो मा। गणादिपूर्वमुच्चार्य वणनादि तदन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारः श्रायन्तरूपम् बिन्दुरुत्तररूपम्
नादः सन्ध्यानां संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निचद्गायत्री छन्दः श्रीमहागणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशाङ्कुशधारणम् अभयं वरदं हस्ते बिभ्राणां मूषकध्वजम् रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितम् भक्तानुकम्प्यं देवं जगत्कारणमुच्यतम् आविर्भूतं च सृष्टयादौ प्रकृतेः पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो वातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्नविनाशन्ये शिवसुताय श्रीवरदमूर्तये नमो नमः। एतद् अथर्वशीरो योधीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्बाध्यते स सर्वतः सुखमीधते स पञ्चमहापातककोपपातकाता प्रमुच्यते सायमधीयानो दिवस्कृतं पापं नाशयति प्रातर्धीयानो रात्रिकृतं पापं नाशयति सायः प्रातो प्रमुज्यनो पापो भवति धर्मार्थकां मोक्षं च विन्दति। इदम् अथर्वशीर्षमशिष्यानदेयं यो यदि मोहादास्यति स पापीयान् भवति सहर्ता वर्तनाढ्यं यं कामधीते तमनेन साधयेत अनेन गणपतिविकिञ्चति सह वाग्मी भवति चतुर्थामनुपश्यति स विद्यावान् भवति इत्यत् अथर्ववाक्यं ब्रह्माद्याचरणं विद्यात् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्जयति स वैष्णवपमो भवति यो लार्जैर्जयति सह यशोवान् भवति सह मेधावान् भवति यो मोदकसहस्रेण जयति स वाञ्छितफलवाप्नोति यः साज्यसमभिर्जयति स सर्वं लभते स सर्वं लभते। अष्टो ब्राह्मणानां समृग्य हित्वा सूर्यवर्चसि भवति सूर्यग्रहे महानद्या प्रतिमा सन्निधौ वाजपत्तो सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महापापात् प्रमुच्यते महादोषात् प्रमुच्यते स सर्वं विविध भवति स सर्वविद भवति य एवं वेदः। ॐ श्री गणेशाय नमः। अथ श्री गणपति अथर्वशीर्षां हरिः ॐ। नमस्ते गणपतये त्वमेवं प्रत्यक्षं तत्त्वमसि त्वमेवं केवलं कर्तासि त्वमेवं केवलं धर्तासि त्वमेवं केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं ऋचं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवसोतारम् अवदातारम् अवधातारम् अवानुचानवशिष्यम् औपश्चात्तात औपुरस्तात्तात अवचोत्तरात्तात अवदक्षिणात्तात अवचूर्धात्तात अवाधरात्तात सर्वतो मा पाहि पाहि समन्तात
त्वां वाङ्मनयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्मामयः त्वां सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं त्वयि तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वां मूलाधारस्थोऽसि नित्यां त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वां ब्रह्मा त्वां विष्णुस्त्वां रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मा भूर्भुवः स्वरोमा गणादिपूर्वमुच्चार्य वणनादि तदन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारः श्रायन्तरूपम् बिन्दुरुत्तररूपं नादः सन्ध्यानां संहिता सन्धिः सैसा गणेशविद्या गणकऋषिः निचद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशाङ्कुशधारणम् अभयं वरदं हस्ते बिभ्राणां मूषकध्वजम् रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्प्यं देवं जगत्कारणमुच्यतम् आविर्भूतं च सृष्टयादौ प्रकृतेः पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो वातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्नविनाशन्ये शिवसुताय श्रीवरदमूर्तये नमो नमः। एतद् अथर्वशीरो योधीते स ब्रह्म भूयाय कल्पते स सर्वविघ्नैर्बाध्यते स सर्वतः सुखमीधते स पञ्चमहापातककोपपातकाता प्रमुच्यते सायमधीयानो दिवस्कृतं पापं नाशयति प्रातर्धीयानो रात्रिकृतं पापं नाशयति सायः प्रातो प्रमुज्यनो पापो भवति धर्मार्थकाम मोक्षं च विन्दति। इदम् अथर्वशीर्षमशिष्यानदेयम् यो यदि मोहादास्यति स पापीयान् भवति सहर्ता वर्तनाध्यं यं कामधीते तमनेन साधयेत अनेन गणपतिविकिञ्चति सह वाग्मी भवति चतुर्थामनुपश्यति स विद्यावान् भवति इत्यत् अथर्ववाक्यं ब्रह्माद्याचरणं विद्यात न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्जयति स वैष्णवमो भवति यो लार्जैर्जयति सह यशोवान् भवति सह मेधावान् भवति यो मोदकसहस्रेण जयति स वाञ्छित फलवाप्नोति यः साज्यसमभिर्जयति स सर्वं लभते
अष्टो ब्राह्मणानां समृग्य हित्वा सूर्यवर्चसि भवति। सूर्यग्रहे महानद्या प्रतिमा सन्निधौ वाजपत्यो सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते, महापापात् प्रमुच्यते, महादोषात् प्रमुच्यते। स सर्वं विविध भवति, स सर्वविद भवति य एवं वेदः। ॐ श्री गणेशाय नमः। अथ श्री गणपति अथर्वशीर्षां। हरिः ॐ। नमस्ते गणपतये त्वमेवं प्रत्यक्षं तत्त्वमसि। त्वमेवं केवलं कर्तासि, त्वमेवं केवलं धर्तासि, त्वमेवं केवलं हर्तासि। त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षात् आत्मासि नित्यं। ऋचं वच्मि, सत्यं वच्मि। अवत्वं माम् अवक्तारम्, अवसोतारम्, अवदातारम्, अवधातारम्, अवानुचानवशिष्यम्, औपश्चात्तात, औपुरस्तात्तात, अवचोत्तरात्तात, अवदक्षिणात्तात, अवचूर्धात्तात, अवाधरात्तात। सर्वतो मा पाहि पाहि समन्तात। त्वां वाङ्मनयस्त्वं चिन्मयः, त्वमानन्दमयस्त्वं ब्रह्मामयः। त्वां सच्चिदानन्दद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि। त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्तो जायते, सर्वं जगदिदं त्वयि तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः। त्वं चत्वारि वाक्पदानि। त्वं गुणत्रयातीतः, त्वं कालत्रयातीतः, त्वं देहत्रयातीतः। त्वां मूलाधारस्थोऽसि नित्यं। त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं। त्वां ब्रह्मा त्वां विष्णुस्त्वां रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मा भूर्भुवः स्वरोमा। गणादिपूर्वमुच्चार्य वणनादि तदन्तरम्। अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम्। एतत्त्वमनुस्वरूपं गकारः पूर्वरूपम्, अकारो मध्यमरूपम्, अनुस्वारः श्रायन्तरूपम्, बिन्दुरुत्तररूपम्। नादः सन्ध्यानां संहिता सन्धिः। सहसा गणेशविद्या गणकऋषिः निचद्गायत्री छन्दः। श्रीमहागणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशाङ्कुशधारणम् अभयं वरदं हस्ते बिभ्राणां मूषकध्वजम्। रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं। रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पै सुपूजितं। भक्तानुकम्प्यं देवं जगत्कारणमुच्यतम्। आविर्भूतं च सृष्टयादौ प्रकृतेः पुरुषात् परम्। एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो वातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्नविनाशन्ये
शिवसुताय श्रीवरदमूर्तये नमो नमः। एतद् अथर्वशीरो योधीते स ब्रह्म भूयाय कल्पते, स सर्वविघ्नैर्बाध्यते, स सर्वतः सुखमीधते, स पञ्चमहापातककोपपातकाता प्रमुच्यते। सायमधीयानो दिवसकृतं पापं नाशयति, प्रातर्धीयानो रात्रिकृतं पापं नाशयति। सायः प्रातो प्रमुज्यनो अपापो भवति, धर्मार्थकाम मोक्षं च विन्दति। इदम् अथर्वशीर्षमशिष्यानदेयम्, यो यदि मोहादास्यति स पापीयान् भवति। सहर्ता वर्तनाढ्यं यं कामधीते तमनेन साधयेत, अनेन गणपतिभिकिञ्चति सह वाग्मी भवति। चतुर्थामनुपश्यति स विद्यावान् भवति। इत्यत् अथर्ववाक्यं ब्रह्माद्याचरणं विद्यात्, न बिभेति कदाचनेति। यो दूर्वाङ्कुरैर्जयति स वैष्णवमो भवति, यो लार्जैर्जयति सह यशोवान् भवति, सह मेधावान् भवति। यो मोदकसहस्रेण जयति स वाञ्छितफलवाप्नोति, यः साज्यसमभिर्जयति स सर्वं लभते, स सर्वं लभते। अष्टो ब्राह्मणानां समृग्य हित्वा सूर्यवर्चसि भवति। सूर्यग्रहे महानद्या प्रतिमा सन्निधौ वाजपत्यो सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते, महापापात् प्रमुच्यते, महादोषात् प्रमुच्यते। स सर्वं विविध भवति, स सर्वविद भवति, य एवं वेदः। ॐ श्री गणेशाय नमः। अथ श्री गणपति अथर्वशीर्षं। हरिः ॐ। नमस्ते गणपतये, त्वमेवं प्रत्यक्षं तत्त्वमसि, त्वमेवं केवलं कर्तासि, त्वमेवं केवलं धर्तासि, त्वमेवं केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षात् आत्मासि नित्यं, ऋचं वच्मि, सत्यं वच्मि। अवत्वं माम् अववक्तारम्, अवसोतारम्, अवदातारम्, अवधातारम्, अवानुचानवशिष्यम्, औपश्चात्तात, औपुरस्तात्तात, अवचोत्तरात्तात, अवदक्षिणात्तात, अवचूर्धात्तात, अवाधरात्तात। सर्वतो मां पाहि पाहि समन्तात। त्वां वाङ्मनयस्त्वं चिन्मयः, त्वमानन्दमयस्त्वं ब्रह्मामयः। त्वां सच्चिदानन्दद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्तो जायते, सर्वं जगदिदं त्वयि तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं कालत्रयातीतः, त्वं देहत्रयातीतः। त्वां मूलाधारस्थोऽसि नित्यं, त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं, त्वां ब्रह्मा त्वां विष्णुस्त्वां रुद्रस्त्वं इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं। ब्रह्मा भूर्भुवः स्वरो मा, त्वं सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। त्वं
गणादिपूर्वमुच्चार्य वणनादि तदन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारः श्रायन्तरूपम् बिन्दुरुत्तररूपम् नादः सन्ध्यानां संहिता सन्धिः सहसा गणेशविद्या गणकऋषिः निचद्गायत्री छन्दः श्रीमहागणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशाङ्कुशधारणम् अभयं वरदं हस्ते बिभ्राणां मूषकध्वजम् रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पै सुपूजितं भक्तानुकम्प्यं देवं जगत्कारणमुच्यतम् आविर्भूतं च सृष्टयादौ प्रकृतेः पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो वातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्नविनाशन्ये शिवसुताय श्रीवरदमूर्तये नमो नमः। एतद् अथर्वशीरो योधीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्बाध्यते स सर्वतः सुखमीधते स पञ्चमहापातककोपपातकाता प्रमुच्यते सायमधीयानो दिवस्कृतं पापं नाशयति प्रातर्धीयानो रात्रिकृतं पापं नाशयति सायः प्रातो प्रमुज्यनो अपापो भवति धर्मार्थकाम मोक्षं च विन्दति। इदम् अथर्वशीर्षमशिष्यानदेयं यो यदि मोहादास्यति स पापीयान् भवति सहर्ता वर्तनाध्यं यं कामधीते तमनेन साधयेत अनेन गणपतिविकिञ्चति सह वाग्मी भवति चतुर्थामनुपश्यति स विद्यावान् भवति इत्यत् अथर्ववाक्यं ब्रह्माद्याचरणं विद्यात न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्जयति स वैष्णवमो भवति यो लार्जैर्जयति सह यशोवान् भवति सह मेधावान् भवति यो मोदकसहस्रेण जयति स वाञ्छितफलवाप्नोति यः साज्यसमभिर्जयति स सर्वं लभते स सर्वं लभते। अष्टो ब्राह्मणानां समृग्य हित्वा सूर्यवर्चसि भवति सूर्यग्रहे महानद्या प्रतिमा सन्निधौ वाजपत्तो सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महापापात् प्रमुच्यते महादोषात् प्रमुच्यते स सर्वं विविध भवति स सर्वविद भवति य एवं वेदः।